नमो नमः। प्रदोषव्रतस्य महत्त्वम्। अस्मिन् दिने कार्तिकमासस्य अन्तिमः उपवासः भवति। अस्मिन् दिने शुभकालस्य पूजाविधिस्य च पालनम् अतीव महत्त्वपूर्णं मन्यते। अयं दिवसः शिवस्य अतीव प्रियः अस्ति। प्रतिमासं द्विवारम् आगच्छति। अस्मिन् समये अयम् उपवासः 13 नवम्बर् दिनाङ्के भविष्यति। ज्योतिषस्य दृष्ट्या प्रदोषस्य महत्त्वं विशेषम् अस्ति। अस्मिन् दिने उपवासं कृत्वा सत्यभक्त्या शिवकुटुम्बं पूजयति स शाश्वतं फलं प्राप्नोति, अपि च जीवनं सुखी एव तिष्ठति। सूर्योदयस्य उपवासस्य दिवसः स्वयमेव शुभः भवति। अयं दिवसः भगवतः शिवस्य मातुः पार्वत्याः च आराधनाय समर्पितः अस्ति। अस्मिन् दिने उपवासेन जीवने सुखं, शान्तिः, सफलता, समृद्धिः च भवति। प्रदोषस्य अर्थः अन्धकारस्य निष्कासनम्। अस्मिन् वर्षे कार्तिकमासस्य अन्तिमः प्रदोषव्रतः नवम्बर् मासे आचर्यते इति विश्वासः अस्ति। यद् एतस्य उपवासस्य पालनेन साधकस्य सर्वे क्लेशाः गच्छन्ति। अतः अद्य वयं तस्मात् बद्धाः महत्त्वपूर्णाः विषयाः ज्ञास्यामः। प्रदोषव्रतस्य शुभसमयः हिन्दूपञ्चाङ्गानुसारं कार्तिकशुक्लत्रयोदशी 1 नवम्बर् दिनाङ्के अपराह्णे 1:01 आरभ्यते, यदा तु 14 नवम्बर् दिनाङ्के प्रातः 3:43 समाप्तं भविष्यति। तादृशेषु सति नवम्बर् मासस्य बुधवासरे प्रदोषव्रतः भविष्यति। अस्मिन् दिने पूजासमयः सायं 9:45 अस्ति। प्रदोषव्रतः 13 नवम्बर् बुधवासरे भविष्यति। अस्य दिवसस्य पूजासमयः सायं 9:45 सायं 25:08 पर्यन्तं भविष्यति। शिवकुलमूर्ति वेदियां स्थापयतु। गङ्गाजलेन प्रतिमाः स्नात्वा सम्यक् शोधयेत्। देसे घृतदीपं प्रज्वाल्य कनेरमदर आकपुष्पमालाम् अर्पयतु। श्वेतचन्दनस्य त्रिपुण्डं शिवस्य उपरि प्रयोजयन्तु। क्षीरहल्वा, फलमिष्टान्न, ठण्डै लस्सी इत्यादीन् अर्पयतु। प्रदोषव्रतकथा पञ्चाक्षरी मन्त्रम् एवं शिवचालीसा पठि। प्रदोषपूजा सायङ्काले अधिकं शुभं मन्यते। अतः प्रदोषकाले एवं पूजां कुर्वन्तु। परदिने उपवासं भङ्गयतु। प्रतिशोधात्मकानि वस्तूनि अपि परिहरन्तु। ॐ नमः शिवाय महामृत्युञ्जय मन्त्र। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमिव बन्धनात् मृत्योर्मुक्षेयमामृतात्। शिवस्तुति मन्त्रदा दा स्वप्नदूषकुन दुर्गाति दौर्मनस्य दुर्भिक्ष दुर्व्यासन दुस्सहय दुर्यशासी उत्पात ताप विष भीतिं स दर्हाति व्याधिश्च नाशयतु मे जगतातमीशः। दुस्साह दुर्यशसि क्रुद्धं विषं भयं क्रोधं च व्याधि शासनातु मे विश्वातमीशः। अस्मिन् वीडियो मध्ये उल्लेखिताः उपायाः, लाभाः, परामर्शाः, कथनानि च केवलं सामान्यसूचनार्थम् एव सन्ति। एतत् वीडियो अन्तिमं सत्यं न मन्यताम् अथवा दावान् न कुर्वन्तु, तथा च स्वविवेकस्य उपयोगं कुर्वन्तु। धन्यवादः। शुभं भवतु।